हरिः ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पोखा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ पयः पृथिव्यां पय ओषधीषु दिव्यन्तरिक्षे पयोधाः पयस्वतेः प्रदिशः सन्तु मह्यम्। ॐ विष्णोरराकमसि विष्णोः स्नप्त्रेस्थो विष्णोः स्योरसि विष्णोर्ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा। ॐ अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता। ॐ चत्वारि शृङ्गात्रयो अस्य पादा द्वे शीरेखे सप्तहस्तासो अस्य त्रिधा बद्धो वृषभोरोरवेति महो देवो मर्त्यान् आविवेश। नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वम् दीर्घायुत्वाय बलाय वर्चसे सुप्रजास्त्वाय सहसा अथो जीव शरदः शतम्। द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरौषधयः शान्तिर्वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वज्ञो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि। ॐ शान्तिः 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 सुशान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु। श्रीरस्तु कल्याणमस्तु शुभं भूयात्। श्रीकृष्णाय नमः। श्रीगोपीजनवल्लभाय नमः। अथ विनियोगः। ॐ अस्य श्रीसुदर्शनकवचमहामन्त्रस्य नारायण ऋषिः श्रीसुदर्शनो देवता गायत्री छन्दः दुष्टं दारयतीति कीलकम् हन हन द्विष इति बीजम् सर्वशत्रुक्षयार्थे सुदर्शनस्तोत्रपाठे विनियोगः। अथ ध्यानम्। सुदर्शनं महावेगं गोविन्दस्य प्रियायुधं ज्वलत्पावकसङ्काशं सर्वशत्रुविनाशनं कृष्णप्राप्तिकरं शश्वद्भक्तानां भयभञ्जनं सङ्ग्रामे जयदं तस्माध्याये देवं सुदर्शनम्। अथ मन्त्रः। ॐ ह्रां ह्रीं ह्रूं नमो भगवते भो भो सुदर्शनचक्र दुष्टं दारय दारय दुरितं हन हन पापं मथ मथ आरोग्यं कुरु कुरु हुं फट् स्वाहा। अथ सुदर्शनकवचम्। ॐ वैष्णवानां हि रक्षार्थं श्रीवल्लभनिरूपितं सुदर्शनमहामन्त्रो वैष्णवानां हितावह यन्त्रमध्ये निरूप्यन्ते चक्राकारं च लिख्यते उत्तरागर्भरक्षा च परीक्षितहिते रतः। ब्रह्मास्त्रवारणं चैव भक्तानां भयभञ्जनः। वधं च दुष्टदैत्यानां खण्डं खण्डं च कारकः। वैष्णवानां हितार्थाय चक्रं धारयते हरिः। पीताम्बरः परब्रह्म वनमाली गदाधरः। कोटिकन्दर्पलावण्यो गोपिका प्राणवल्लभः। श्रीवल्लभकृपानाथो गिरिधृक्शत्रुमर्दनः। दावाग्निपानकर्ता च गोपीभयनिवारकः। गापालो गोपकन्याभिः समावृत्तोऽधितिष्ठते। व्रजमण्डलप्रकाशी च रामकृष्णजगन्मयः। गोगोपिका समाकीर्णो वेणुवादनतत्परः। कामरूपी कलावांश्च कामिन्यां कामदो विभुः। मन्मथो मथुरानाथो माधवो मकरध्वजः। श्रीधरः श्रीकरश्चैव श्रीनिवासः सतां गतिः। भुक्तिदो मुक्तिदो विष्णुर्भूधरो भूतभावनः। सर्वदुःखहरो वीरो दुष्टदैत्यविनाशकः। श्रीनृसिंहो महाविष्णु श्रीनिवासः सतां गतिः। चिदानन्दमयो नित्य पूर्णब्रह्मः सनातनः। कोटिभानुप्रकाशी च निश्चितार्थस्वरूपकः। भक्तप्रियः पद्मनेत्रो भक्तानां वाञ्छितप्रदः। हृदि कृष्णो मुखे कृष्णो नेत्रे कृष्णश्च कर्णयोः। भक्तिप्रियश्च श्रीकृष्ण सर्वं कृष्णमयं जगत्। कालमृत्युयमाहूतं भूतप्रेतो न दृश्यते। पिशाचाराक्षसाश्चैव हृदि रोगाश्च दारुणः। भूचराखेचरा सर्वे डाकिनी शाकिनी तथा। नाटकं चेटकं चैव छलं छिद्रं न दृश्यते। अकाले मरणं तस्य शोकदुःखं न लभ्यते। सर्वविघ्नं क्षयं याति रक्ष मे गोपिका प्रिय। भयदावाग्निचौराणां विग्रहे राजसङ्कटे। व्यालव्याघ्रमहाशत्रु वैरिबन्धो न लभ्यते। आधिव्याधिहरश्चैव ग्रहपीडाविनाशनम्। इमे 17 श्लोका यन्त्रमध्ये च लिख्यते। वंशवृद्धिर्भवेत्तस्य श्रोता च फलमाप्नुयात्। कृष्णाष्टमीं समारभ्य यावत् कृष्णाष्टमी भवेत्। देवं ध्यात्वा जपेन्मन्त्रमयुतानां चतुष्टयम्। वैष्णवानां हि रक्षार्थं वैष्णवानां हिताय च। सुदर्शनमहामन्त्रो लभते जयमङ्गलम्। सर्वपापहर कृष्ण त्वामहं शरणं गतः। इति श्रीमद्वल्लभाचार्यचरणविरचितं श्रीसुदर्शनकवचं सम्पूर्णम्। सौराष्ट्रदेशे विशदेति रम्ये ज्योतिर्मयं चन्द्रकलावतंसं भक्तिप्रदानाय कृपावतीर्णं तं सोमनाथं शरणं प्रपद्ये। तं सोमनाथं शरणं प्रपद्ये। कृपावतीर्णं तं सोमनाथं शरणं प्रपद्ये। तं सोमनाथं शरणं प्रपद्ये। सौराष्ट्रदेशे विशदेति रम्ये ज्योतिर्मयं चन्द्रकलावतंसं भक्तिप्रदाना यकृपावतीर्णं तं सोमनाथं शरणं प्रपद्ये। तं सोमनाथं शरणं प्रपद्ये। सौराष्ट्रदेशे विशदेति रम्ये ज्योतिर्मयं चन्द्रकलावतंसं भक्तिप्रदाना यकृपावतीर्णं तं सोमनाथं शरणं प्रपद्ये।